श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्चपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्तिञ्जराय विजेमते पथेनां पतये नमो नमः बभ्रुसायुज्ञाजनेतानां पतये नमो नमः हरिकेशायोपगीते पृष्ठानां पतये नमो नमः भवस्य यज्ञे पतये नमो नमः रुद्राय तदागिने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमः रोहिताय स्तपतये वृक्षाणां पतये नमो नमः मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः सुगन्धये वार्यवस्त्राय औषधीनां पतये नमो नमः उच्छेर्घोषाय ग्रन्थये तथ्येनां पतये नमो नमः कृत्स्नवीताय तामते त्वनां पतये नमो नमः नमः सहमानाय निव्याजन आव्याजनीनां पतये नमो नमः ककुभाय निषङ्गिने सेनानां पतये नमो नमः निषङ्गिने तस्कराणां पतये नमो नमः वञ्चते परिवञ्चते स्थायूनां पतये नमो नमः निषेधवे परिचरायान्यानां पतये नमो नमः सुखाविद्यो जगागं सत्यं सतां पतये नमो नमः नक्तञ्च नमो ईशने कीर्तराय पुरुषाणां पतये नमो नमः निषमद्धन्वाविद्यश्चवो नमो नमः आतन्वानेभ्यः प्रददानेभ्यश्च वो नमो नमः आयुष्यभ्यश्च वो नमो नमः स्वभ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः सुपद्भ्यो जाग्रभ्यश्च वो नमो नमः तिष्ठत्प्रदाभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यः अश्वेभ्यः अश्वपतिभ्यश्च वो नमो नमः आव्यादिनी नमः आव्यादिनेभ्यः नमो नमः गगनाभ्यश्च वो नमो नमः गुराते धर्मगुप्ते ओं गुप्तेभ्यो नमो गणाभ्यश्च वो नमो नमः गुप्तेभ्यो गुप्तविद्यश्च वो नमो नमः व्रातेभ्यो व्रातविद्यश्च वो नमो नमः गणेभ्यः गणपतिभ्यश्च नमो नमः विरूपेभ्यः स्वरूपेभ्यश्च वो नमो नमः महाभ्यः सर्वगेभ्यश्च नमो नमः रतेभ्यो रतेभ्यश्च वो नमो नमः रतेभ्यः रतपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संगहेतृभ्यश्च वो नमो नमः तक्षभ्यर्थकारेभ्यश्च वो नमो नमः पदारेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्ठेभ्यः निकारेभ्यश्च वो नमो नमः विशकृद्धन्वकृभ्यश्च वो नमो नमः मृगेभ्यः स्मरेभ्यश्च वो नमो नमः स्वभ्यस्मृतिभ्यश्च वो नमो नमः नमो भवाय च रुद्राय नमः सर्वाय प्रचोदये च नमो नीलग्रीवाय श्रीकण्ठाय नमः कवक्तने च व्यक्तकेशाय च नमः कवक्तने च व्यक्तकेशाय नमः सहस्राक्षाय सुगन्धाय च केशाय च पुष्पाय नमः मेरुश्रमाय श्रीगणाय च नमो अस्माय वामाय नमः प्रदेश वरिषिय च नमः वृद्धाय संवृद्धाय च नमः अग्र्याय प्रथमाय च नमः आसवे जलाय नमः श्रीज्ञाय श्रीज्ञाय नमः गुण्याय नमः संज्ञाय नमः स्तोत्याय दीप्ताय ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय नमः देवाय कलवाय नमः जगन्याय पुण्याय नमः सूर्याय प्रसद्याय नमः याम्याय क्षेम्याय कुटुम्बद्याय कल्याय नमः श्लोक्याय कामस्कन्याय नमः मन्याय कक्षाय नमः श्रवाय प्रश्रवाय नमः आश्रयनाय चासुराय नमः सूराय विन्दते च नमो बिल्वने नमो वर्मणे च रूपिणे च नमो बिल्वने च सुमताय च नमो सुताय च सुतजनाय च नमो दुर्मुख्याय च आन्याय च नमो कृष्णाय च प्रपुरुषाय च नमो दूताय च दत्ताय च नमो शृङ्गाय च शिवमय नमो तीक्ष्णैषमे स्वायुधने च स्वायुधाय च धर्माय च कृत्याय कृत्याय च काक्याय च नेत्याय च सस्याय च रत्नाय च नाद्याय च आयुधाय च नमः कोप्याय च पत्याय च नमः वर्षाय च वर्षाय च नमः ऐक्याय च कृत्याय च नमः इन्द्रियाय च कृत्याय च नमः वाच्याय च रश्म्याय च नमः वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च प्रचोदय च नमः उग्राय च भीमाय च नमः अग्रेवदाय च सूर्यवदाय च नमः अन्द्रियहनेशे च नमः वृक्षेभ्यः हरकेशे च नमः ताराय च नमः भगाय च नमः योगाय च नमः शङ्कराय च नमः स्त्राय च नमः शिवाय च नमः शङ्कराय नमः स्त्राय नमः शिवाय रुद्राय नमः सिद्धाय पुण्याय नमः पार्याय नमः प्राज्याय प्रतनाय प्रतनाय नमः आधार्याय च राष्ट्याय नमः षष्ट्याय च व्यन्याय च गत्याय प्रवाह्याय च नमः यज्ञाय च प्रवत्याय च नमः कात्याय कफरेष्टाय नमः पुनर्याय च वेष्टाय नमः पाकं सव्याय च दस्याय च नमः षष्ट्याय च धरत्याय नमः लोक्याय च लोक्याय नमः गुण्याय उवम पूर्वज्याय कर्याय शून्याय च पन्याय च पनर्याय च नमः भगवमानाय विद्यते च मनाक्तिकृते च पक्ष्यते च मक्ष्येभ्यो देवानागोमरेभ्यः नमः विचमृत्येभ्यो नमः विचमृत्येभ्यः नमः आनिधर्येभ्यो नमः आनिवृत्येभ्यः